ध्यानश्लोकम् पीताम्बरं करविराजितचङ्गचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये समनिसं प्रतिभावयामि। 10వ दशकं वैकुण्ठवर्तितफलोदभवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् स्थाप्नोनि पूरुहमयानि ददातिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामतामसपदार्थविधानतूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिञ्च सनत्कुमारं ते सृष्टिकर्मणि तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीं तावत् प्रकोपमुदितं प्रतिरुन्ततोऽस्य ब्रूमत्यतो जनिमृडो भवदेकदेशः नामानि मे गुरुपदानि च विरिञ्चेति आदौ रुरोध किल तेन स रुद्रनामा एकादशाक्वयदया च विभिन्नरूपं रुद्रं विदाय तयिता वनिताश्च तत्त्वा तावन्त्यतत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्रापि सृष्टभयदाकृतिरुद्रसङ्क सम्पूर्यमानभुवनत्रयपीडचेताः मामा प्रजासृज तपश्चरमङ्गलायेति आचष्टतं कमलपूर्ववधीरिदात्मा तस्यादसत्करसि कस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायद भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नदकर्तमञ्च वाणीं विदाय विधिरङ्गजसङ्गुलोऽभूत् त्वत्पोदितैः सनकदक्षमुखैस्तनूजैः उत्पोदितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्च दूराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानननुभाय मदतेहमजो विभज्य स्त्रीभूंसपावमभजद् मनुदत्वदूप्यां ताप्याञ्च मानुषकुलानि विवर्तयंस्त्वं गोविन्दमारुदपुरादिवरुन्तिरोगान्। श्रीहरिये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द। 11వ दशकम् क्रमेण सर्गे परिवर्तमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुदमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीदकश्या भवद्दिदृक्षून् भवनं विवीक्षून् त्वास्तौ जयस्तान् विजयोऽप्यरुन्तां तेषाञ्च चित्ते पदमापगोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रशेष्टौ कष्टौ युवां दैत्यकदिं भजेतं निधि प्रक्षप्तौ भवशास्त्रिदौतौ हरिस्मृतिर्नोस्त्विदीर्णे मधुस्तान् ततेदताज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तान् अभिराममूर्त्या प्रसाद्यकीर्पि स्तुवदो मुनीन्द्रान् अनन्यनाथावदपार्षदौ तौ सम्प्रभयोगेन भवैस्त्रिभिर्माम् उपेदमिद्यात्तकृपं न्यकादीः
त्वदीयभृत्यावद कश्यपाक्तौ सुरारिवीरौ उदितौ तिदौ त्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिभुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादमशेषलोकं वृषान्यरुन्तां निजवासनान्तौ तयो हिरण्याक्षमहासुरेन्द्रः रणाय तावन् अनवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार कर्वाद् विनदन् कदावान् तदो जलेक्षात् सदृशं भवन्तं निशम्य पप्रामः कवेशयं स्वां भक्तैकदृश्य सकृपाणि ते त्वं निरुन्तिरोकान् मरुतालयेश। श्री हरे नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। 22வது दशकम्। अजामिलो नाम महीसुरः पुरा चरन् विभूतर्मपदान् गृहाश्रमे पुरोत्किराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽभिदः कृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ततौ भवन्नामयुते सुधेरतिं संहृदयुकाले यमराजकिङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् विया पुरामनाक्त्वत्स्मृतिवासनाफलात् जुहावनारायणनामकं सुदं तुराशयस्यापि तदात्वनिर्कद त्वदीयनामाक्षरमात्रवैभवात् पुरोऽपि वेदुर्भवदीयपार्षदाः चतुर्भुजाः पीतपडा मनोहराः अमुञ्च सम्भाष्य विकर्षतो पडान् विमुञ्चतेत्यारुरुदुःफलातमी निवारितास्ते च भवज्जनैस्तथा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि पोतण्डनमस्ति पण्डिताः न निष्कृति किं विदिता भवातृषाम् इति प्रभो त्वत्पुरुषा पपाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवादुनिकृन्तदित्वयिम् इति प्रभो त्वत्पुरुषा पपाशिरे अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिकृता यदग्रहीनामभयाकुलो हरेः इति प्रभो त्वत्पुरुषा पपाशिरे नृणामभूत्याभिमुकुन्दकीर्तनं दहत्यकौकान् महिमास्य दातृषः यदाग्निरेतांसि यदौक्षधं कदान् इति प्रभो त्वत्पुरुषा पपाशिरे इदिरितैर्याम्यपडैरभाश्रुते भवत्पडानां च कनेतिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पडैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशीर्षक् उच्चकैः सदेव वातालयनाथ पाहि मां। श्री हरे नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। 29வது दशकम्। उत्कच्छतस्तव करात् अमृतं हरसु दैत्येषु तान् अचरणान् अनुनीयते वान् सत्यस्तिरोदचितदेव भवत्प्रभावात् उद्यत्स्वयूत्यकलहादिति चापभूवुः श्यामामृचाभिवयसाभितनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलपङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे
दृष्णाकुला प्रतिययुत्वतुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधाम् इमाम् इति आरूढरागविवशान् अभियाचदोमून् विश्वस्य ते मयि कदं कुलटास्मि दैत्याः इत्यालपन्नभिसुविश्वसितान् अतानीः मोदात्सुता कलशमयेषु तदत्सु सा त्वं तुश्चेष्टितं मम सहस्त्वमिति ब्रुवाणा भङ्क्तिप्रभेदवैनिवेशितदेवदैत्याः लीलाविलासकदिभिः समदासुदां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु देशो जोषं स्थितेष्वदसमाप्य सुधां सुरेषु त्वं भक्तलोकवशको निजरूपमेत्य स्वर्पानुमर्तपरिपीतसुदं व्यलावीः त्वक्तसुधाहरणयोग्यफलं परेषु दत्त्वा कदे त्वयि सूरैकलु देव्यगृह्णन् घोरेदमूर्च्छदिरणे फलिदैत्यमाया व्यामोहिते सुरगणे त्वमिह विरासि त्वं कालनेमिम् अधमालिमुखान् जगन्त शक्रो जगानपलिजम्बबलान् सभागान् शुष्काद्रतुष्करवते नमुचौचलूने पेनेन नारदकिराण्यरुणोरणं त्वं योषावभुत्तनुजमोहनमाहिदं ते श्रुत्वा विलोकनकुतूहलवान् महेशः कूदै समं गिरिजया च कदः पदं ते स्तुत्वा प्रभीदभिमदं त्वमदोतिरोधा आरामसीमणि च कन्दुककादलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेक्षवीक्ष्य विगलद्वसनां मनोपू वेकादनङ्करिभुरङ्गसमालिलिङ्ग भूयो विविद्रुतवतीम् उपधाव्यदेवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितत्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववादनिकेतनाद स्वामी शरणमय्यप्प श्री हरिये नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द 30వ दशकम् शक्रेण संयदिहतो विपलिर्महात्मा शुक्रेण जीवितधनुक्रदुवर्तितोष्मा विक्रान्तिमान् भयनिलीनशुरां त्रिलोकीं शक्रे वशे स तव चक्रमुखात् अभीतः पुत्राप्तिदर्शनवशात् अदितिर्विषण्णा तं काश्यपं निजपदिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि भयोव्रताख्यं सात्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावतौ त्वयि निलीनमतेरमोष्याः श्यामश्चतुर्भुजबभू स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासि त्वं काश्यपे तपसि सन्निधत्ततानीं प्राप्तोऽसि कर्पमदिते प्रणुतो विधात्रा प्रासूद च प्रकटवैष्णवदिव्यरूपं सात्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृतदूर्यकोशे पत्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं दक्षिणे पडुतमं वडुरूपमाताः तावत् प्रजापतिमुखैरुपनीयमौञ्ची तण्डाजिनाक्षवलयादिभिरच्यमानः ते दीप्यमानबभूयि च कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधं पात्रेण पाविमहिमोचितकौरवं प्राक् व्यावृण्वतेव तरणीं चलयन्नयासीः छत्रं परोष्मदीरणार्थमिवातदानः तण्डं च तानवजनेष्विव सन्निधातुं ताम्नां
तां नर्मदोत्तरतडे हयमेधशालाम् आसेतुषी रुचा तव रुक्तनेत्रैः पास्वान् किमेषतः नोऽनुसनत्कुमारः योगीनुकोऽयमिति शुभ्रमुखैः शशङ्के आनीदमाशु बुभृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादौ तत्तोयमन्वधृतमूर्तनितीर्थतीर्थं प्रह्लादवंशजदया क्रतुभिर्द्विजेषु विश्वासधोनुदतं तिदिशोऽभिलेभे यत्ते पदाम्बुगिरिसस्य शिरोऽपिलाल्यं सत्वं विभो कुरु पुरालय पालयेताः। श्रीहरिये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।